అస్మద్గురుభ్యో నమ శ్రీ సీతారామచంద్రమూర్తి పద్మాలకు నమస్కారం చేసుకుంటూ వీడియోలోకి వెళ్ళిపోదాం సంక్షేప రామాయణ యొక్క ఫలితాలు మీ అందరికీ తెలుసు ఒక మంచి రోజు చూసుకుని మంగళవారం ఏకాదశి శనివారం ఇలాంటి రోజులలో పారాయణం మొదలు పెట్టండి శ్రీ వాల్మీకి మహర్షి విరచిత శ్రీమద్ రామాయణం బాలకాండ ప్రథమ సర్క శ్రీరామ పట్టాభిషేకం చిత్రపటం ఎదురుగా పెట్టుకుని చక్కగా రెండు ఆవునేతి దీపాలు వెలిగించి ఆచమనం చేసి సంకల్పం చెప్పుకొని కూర్చుని చదవండి ఇంకేం అక్కర్లేదు మీరు బెల్లం ముక్క నైవేద్యం పెట్టండి ప్రతిరోజు చదవండి మహా అయితే మీకు పావు గంట నుంచి ఇరవై నిమిషాలు పడుతుంది అంతే శుక్లాంబరధరం విష్ణు శశివర్ణం చతుర్భుజం ప్రసన్న వదనం ధ్యా సర్వ విఘ్నోపశాంత పద్మార్కం గజాన మహర్నిసం అనేకదం तं भक्तानाम् एकदन्तमुपास्महेत् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतम् आधारः सर्वविद्यानां हयग्रीवमुपास्महेत् कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कवितालोकान् वन्दे वाल्मीकि वाल्मीकिकोकिलम् आपदाम दातारं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् वाल्मीकिरामायणान्तर्गत संक्षिप्तरामायणं बालकाण्ड मोदटि सर्ग ॐ तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् कोन्वस्मिन् साम्प्रतं लोके कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधः द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहम् श्रोतुम् परं कौतूहलम् हि मे महर्षे त्वम् समर्थोऽसि ज्ञातुमेवंविधम् नरम् श्रुत्वा चैतत् त्रिलोकज्ञः वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्या प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ए त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहम् बुद्ध्वा तैर्युक्तः श्रूयताम् नरः इक्ष्वाकुवंसप्रभवः रामो नाम जनैः श्रुतः नियतात्मा महावीर्यः द्युतिमान् धृतिमान्वसी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलां सो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वास आजानु आजाबा सुशिरा सुललाट सुविक्रम सम विभक्तांग प्रतापवान्न वा लक्ष्मीवान लक्ष्मीवांशुल्क्षण धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्विज्ञानसम्पन्नः सुचिर्वस्य समाधिमान् प्रजापतिः समश्रीमान् धातारिपुनिशोदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः सर्वदाभिकतः सद्भिः समृद इ समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैकप्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण विष्णुना सदृसो वीर्ये सोमवत्प्रियदर्शनः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमम् ज्येष्ठं श्रेष्ठ गुणैर्युक्तम् प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तम् प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकयीम् कै। पूर्वम् दत्तवरा देवी वरमेनम् विवासनं च रामस्य भरतस्याभिषेचनं सत्यवचनाद्राजा धर्मपासेन संयतः विवासयामासुतं रामं दशरथ सजगामवनं स वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तम् प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरम् दयितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यम् प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामम् शशिनम् रोहिणी यथा पौर्यैरनुगतो दूरम् पित्रा दशरथेन च श्रृङ्गिबेरपुरे सूतम् गङ्गाकुले व्यसर्जयत् गुहमासाध्य धर्मात्मा निषादाधिपतिम् प्रियम् गुहेन सहितो रामो लक्ष्मणेन च सीतया तेवनेन वनम् गत्वा नदी बहुदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथम् कृत्वा रममाणावनेत्रयः देवगन्धर्वसङ्कासाः तत्र तेण्यवसंसुखम् चित्रकूटम् गते रामे पुत्रशोकातुरस्तदा राजा दशरथ स्वर्गं जगाम मृते तु तस्मिन् भरतः वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राजाय नैच्छद्राज्यं महाबलः रा स वीरः रामपादप्रसादकः दत्वा तु सुमहात्मानम् रामम् सत्यपराक्रमम् अयाच भ्रातरम् रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञम् इति रामं वचो ब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायसाः न चैच्छत्पितुरादेशात् राज्यम् रामो महाबलः पादुके चास्य राज्याय न्यासम् दत्त्वा पुनः पुनः निवर्तयामास ततः भरतम् भरताग्रजः सकाममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोत्राज्यम् रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धोजितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रः दण्डकान् प्रविवेशः प्रविश्यतु महारण्यम् रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभम् गम् ददर्शः सुतीक्ष्णम् चाप्यगस्त्यम् च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्छैव जग्राहैन्द्रं सरासनम् खड्गं च परमप्रीतः णीचाक्षय चाक्षयसायकौ वसत्तस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसां स तेषां प्रतिशुस्राव राक्षसानां तथा वने प्रतिज्ञातश्च रामेण वदः संयति राक्षसाम् ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी निरूपिता सोऽर्पणखा राक्षसी कामरूपिणी ततः सोऽर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् रं त्रिशिरसं चैव दोषणं चैव राक्षसं निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसाम्निहतान्यासन् सहस्राणि चतुर्दशा ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायम् वरयामास मारीचम् नाम राक्षसं वार्यमाणः बहुसः मारीचेन स रावणः न विरोधो बलवता रावण तेन ते अनादृत्यतु तद्वाक्यम् रावणः कालचोदितः जगामसः मारीचः तस्याश्रमपदं तदा तेन मायाविना दूरम् अपवाह्य नृपात्मसौ जहार भार्याम् गृध्रम् हत्वा जटायुषम् गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिली राघवः शोकसन्तप्तः विललापाकुलेन्द्रियः ततस्थेनैव शोकेन गृध्रम् दग्ध्वा जटायुषम् मार्गमाणो वने सीताम् राक्षसं सन्ददर्शः नाम रूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहुः ददाह स्वर्गतश्च सः स चास्य कथयामास सबरीं धर्मचारिणीं श्रमणीं अभिगच्छेति राघव सोऽभ्यगच्छन् महातेजाः सबरीं शत्रुसूदनः सबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वा नरेणहा हनुमद्वचनाच्छैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं संसद्रामो महाबलः आदितस्तद्यथावृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकारसख्यम् रामेण प्रेतश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनम् प्रति रामाया सर्वम् प्रणयाद्दुःखितेन च प्रतिज्ञातम् च रामेण तदा वालिवधम् प्रति वालिनश्च बलम् तत्र कथयामास वानरः सुग्रीव शङ्कितश्चासीत् नित्यम् वीर्येण राघवे राघवप्रत्ययार्थम् तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवः महापर्वतसन्निभम् उस्मयित्वा महाबाहुः प्रेक्ष्यश्चास्ति महाबलः पादाम् गुष्ठेन चिक्षेपाम् सम्पूर्णम् दशयोजनम् बिभेद च पुनस्थालान् सप्तैकेन महेशुना, गिरिम्रसातलं रसातलं चैव जनयन् प्रत्ययम् तदा ततः प्रीतमनास्थेन विश्वस्तः स महाकपिः किष्किन्धाम् रामसहितः जगाम च गुहाम् तदा ततो गर्जत् हरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरिश्वरः अनुमान्य तदा ताराम् सुग्रीवेण समागतः निजघान च तत्रैनम् रेणैकेन राघवः ततः सुग्रीव वचनात् हत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयेत् स च सर्वान् समानीयम् वानरान् वानरर्षभः दिश दिदृक्षुर्जनकात्मजां ततो गृध्रस्य वचनात् सम्पातेर्हनुमान् बलिं सतयोजन विस्तीर्णम् पुप्लुवे लवणार्णवम् तत्र लङ्काम् समासाद्य पुरीं रावण ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गताम् निवेदयित्वाभिज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मर्दयामासतोरणं पञ्चसेनाग्रगान्हत्वा सप्तमन्त्रिसुतानपि सोरमक्षं च निष्पिष्य ग्रहणं समुपागमत् अस्त्रेणोन्मुक् मात्मानम् ज्ञात्वा पैता महाद्वरात् मर्शयन् राक्षसान्वीरः यन्त्रिणस्थान्यदृच्छया ततो दग्ध्वा पुरीं लङ्काम् ऋते सीतां च मैथिलीं रामाय प्रियमाख्यातुम् महाकपिः सोऽभिगम्य महात्मानम् कृ रामम् प्रदक्षिणम् न्यवेदयदमेयात्मा दृष्टासीतेति तत्त्वतः ततः सुग्रीवसहितः गत्वा तीरं महोदधे समुद्रम् क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानम् समुद्रः सरिताम् पतिः समुद्रवचनाच्छैव नळं सेतुमकारयत् तेन गत्वा पुरीं लङ्काम् हत्वा रावणमाहवे राम सीतामनुप्राप्य पराम् व्रीडामुपागमत् तामुवाच ततो रामः परुषं जन अमृष्यमाणा सा सीता विवेशज्ज्वलनं सती ततोऽग्निवचनात् सीताम् ज्ञात्वा विगतकल्मषाम् बभो रामः सम्प्रहृष्टः पूजितः सर्वदैव तैः महता त्रैलोक्यम् सचराचरम् स देवर्षिगणम् तुष्टम् राघवस्य महात्मनः अभिषिच्य च लङ्कायाम् राक्षसेन्द्रम् विभीषणम् कृतकृत्यस्तदा रामः विज्वरः प्रमुमोदः देवताभ्यो वरम् प्राप्य समुत्थाप्य च वानरान् अयोध्याम् प्रस्थितो रामः पुष्पकेन सुहृद्वृतः भरद्वाजाश्रमम् गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकम् रामः हनुमन्तं यसर्जयत् पुनराख्यायिकाम् जल्पन् सुग्रीवसहितश्च सह पुष्पकम् तत् समारुह्यः नन्दिग्रामम् ययोतदाम् नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नगः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् परुष्टो मुदितो लोकः तुष्टः पुष्ट सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्ष न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्चाविधवा नित्यम् भविष्यन्ति पतिव्रताः न चाग्निजम् भयम् किञ्चित् नाप्सुमज्जन्ति जन्तवः न ना वातजम् भयं किञ्चित् नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगे तथा अश्वमेधसतेरिष्ट्वा तथा बहु सुवर्णकैः गवां कोट्ययुतं दत्त्वा विद्वद्भ्यो विधिपूर्वकम् असङ्ख्येयं धनं दत्त्वा महायसाः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकम् प्रयास्यति इदम् पवित्रम् पापघ्नम् पुण्यम् वेदैश्च सम्मितम् यः पठे द्रामचरितम् सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यम् पठन् रामायणम् नरः सपुत्रपौत्रसगणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वा वृषभ त्वमीयात् साक्षत्रियो भूमिपतित्वमीयात् वणिग्जनः पण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे प्रथमसर्गः ॐ श्रीरामार्पणमस्तु स्वस्तिः